हरि ओम श्री गुरुभ्यो नमः। भगवद गीता तृतीयोध्यायः श्लोकं 19। तस्मादसक्तस्सततम् कार्यं कर्म समाचर कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः परमाप्नोति पुरुषः तस्मादसक्तः सततम् कार्यं कर्म समाचर तस्मादसक्तः सततम् कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः तस्मादसक्तः सततम् कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः।